सावित्रीबाई फुले। महाराष्ट्रस्य नायगाव नामनी स्थाने सावित्रीबाई महोदयायाः जन्म अभवत्। सा महाराष्ट्रस्य प्रथमा महिला शिक्षिका आसीत्। सप्तदशवर्षीया सा पतिना ज्योतिबा फुले महोदयेन सह प्रदेशस्य प्रथमं कन्या विद्यालयम् आरभत। सामाजिक कुरीतिनां सावित्री मुखरं विरोधम् अकरोत्। सा नैकाः संस्थाः प्रशासनकौशलेन संचालितवती। तस्याः काव्यफुले सुबोधरत्नाकर काव्यसङ्कलनद्वयं वर्तते। दुर्भिक्षकाले प्लेग काले सा अविरतं सेवारता। सा स्वयं अपि असाध्यरोगेण ग्रस्ता। तस्याः निधनम् अभवत्।